గోవింద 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 उभावामिन्द्राग्नी आहुवध्य उभारादसः सहमादयध्यै उभादातारा विशाकोरयेण उभावाचस्य सातये हुवेवाम् अश्रवगो हि भोरिदावत्तरावाम् विजामातुरुतवाघास्यालात् अथा सोमस्य प्रयते युवभ्यामिन्द्राग्नी स्तोमञ्जनयामि नव्यम्
इन्द्राग्नीनवतिं पुरोधासपत्नीरथोनुतम् साकमेकेन कर्मणा सुजन्नस्तामन्नवजातमत्येन्द्राग्नि वृत्रहणाजुषेथाम् उभाहि वागो स्वहवाजो हवीमिता वाजगो सत्य उशते ज्येष्ठा वयमत्वापथस्पते रथन्नवाजदातये धिये पूरन्न यज्महि पथस्पथः परिपतिं वजस्य कामेन कृतो अभ्यानडर्कम् स नो राजच्छुरुधश्चन्द्राग्राधियन्धियगो शेषधातिप्रपोषा क्षेत्रस्य पतिना वयगो हितेनेव जयामसि कामश्वं बोधयित्वा च न मृडातीदुषे क्षेत्रस्य पते मधुमन्तमूर्मिं धेनुरिवपयो अस्मासु दुक्ष्वा मधुश्च तं घृतमिव सुपोतमृतस्य नः पतयो मृडयन्तु अग्नेन यसुपथाराये अस्मान् विश्वानि देव वयुनानि विद्वान् युयोध्यस्मज्जुहुराणमेनु भूयिष्ठान्ते नम भुक्तिं विधेम आदेवानामपि पन्थमगन्मयच्छक्नवामतदनुप्रवोढुम् अग्निर्विद्वान् स यजात् सेदुहोत सो अध्वरान् सरुतोन् कल्पयाति यद्वाहिष्ठन् ददग्नये बृहदर्च विभावसो महिषीवद्वद्रयस्त्वद्वाज उदीरते अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पोश्च पृथ्वी बहुलान उर्वि भवातोकायतनया यजय्योः त्वमग्ने प्रतपासि देव आमर्त्येष्वा त्वय्यग्नेष्वीड्यः यद्वा वयं प्रमिणाम व्रतानि विदुषा देवा विदुष्टरासः अग्निष्टद्विश्वमापृणाति विद्वान् येभिर्देवागो ऋतुभिः कल्पयाति शतमानं भवति शतायुः पुरुषः शतेन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठति हरिः ओम् गोविन्द